पितृयानि अग्निहोत्रिणः अयं विशेषः वर्तते। उपनिषत्सु वर्णिमाना प्रक्रिया किञ्चित् अन्यथा अस्ति, विष्णुपुराणे किञ्चित् अन्यथा अस्ति। विष्णुपुराणे देशविशेषरूपेण इदम् उभयं वर्णितं। तत्र ध्वजक्रस्य भागत्रयं कृत्वा उत्तरमध्यमदक्षिणभागाः इति, तत्र पुनः नागवीथि अजवीथि इत्येवं वर्णयित्वा अजवी क्वचित् देशे तस्य स्थितिः नाम यत्र दक्षिणायने ऋषयः वसन्ति सः वर्णितः। उत्तरं यदगस्त्यस्य अजवीथ्याश्च दक्षिणं पितृयानस्समयपन्थाः वैश्वानरपथाद्वैः इति क्वचित् देशविशेषे एतत् पितृयानम् अथवा दक्षिणायनं वर्तते। एवमेव नागवीत्युत्तरं यच्च सप्तर्षिभिश्च सप्तर्षिभ्यश्च दक्षिणम् उत्तरसवितुः पन्थाः देवयानश्च संस्कृताः इति। किन्तु उपनिषत्सु यदा पश्यामः तत्र मरणानन्तरं येन मार्गेण गच्छन्ति तत् मार्गद्वयम् उत्तरायणं दक्षिणायनम् इति। तत्र कर्मिणः दक्षिणायनेन गच्छन्ति, यथा वयं गीतायां पठामः तत्र अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति इति उत्तरायणं वर्णितम्। अनन्तरं तद्विपरीततया धूमो रात्रिस्तथा कृष्णः इति दक्षिणायनस्य वर्णनमपि कृतम्। उपनिषत्सु प्रायः प्रत्युपनिषदम् अनयोः देवयानत्रयानयोः विषये वर्णनं दृश्यते, प्रायः प्रत्युपनिषदं निरूपणमस्ति। किन्तु देवयाने याः इदानीम् अग्निः उत्तरायणम् इत्यादिकं यज्ञश्रूयते तस्य स्वरूपं किम् इति तु ब्रह्मसूत्रे तद् भाष्ये च निर्णीतम्। अग्निः ज्योतिः शुक्लपक्षः इत्युक्तौ इमानि किं मार्गस्य चिह्नभूतानि उत देवताः इति विचार्य यद्यपि मार्गचिह्नानि इति भान्ति किन्तु मार्गचिह्नानि न एते तु एताः देवताः भवन्ति। आतिवाहिकास्कल्लिङ्गा इत्यधिकरणमस्ति, अर्थात् यः उपासकः देवयानेन गच्छति स तु अत्यन्तं निर्बलः वर्तते, स्थूलशरीरस्य अभावात् सूक्ष्मशरीरमात्रं गच्छति, किञ्चिदपि कर्तुं गमनादिकं कर्तुम् असमर्थः। देवताः अर्थात् शुक्लपक्षः उत्तरायणम् इत्येवं तत्तत् कालाभिमानि देवताः इव तम् उपासकं नयन्ति इति वर्णनम् उपनिषत्सु दृश्यते। अत्र विष्णुपुराणे तथा विवरणं नोपलभ्यते। अनन्तरं उत्तरायणदक्षिणायनविषये तत्र ब्रह्मसूत्रे अनेकधा चर्चा कृता। उत्तरायणे गताः ब्रह्मलोकं गच्छन्ति चेत् तर्हि कश्चित् उपासकः दक्षिणायने म्रियते, सः ब्रह्मलोकं गच्छेन्न वा? तेन केवलं दक्षिणायने मरणं प्राप्तम् एकस्मादेव हेतोः सः किं ब्रह्मलोकं न गच्छति इत्यादिकं विचार्य एवं नास्ति, एताः देवताः पुनश्च गीतायां यदुक्तम् अग्निर्ज्योतिरः शुक्लः तत्तु योगिनः प्रतिस्मर्यते स्मार्ते चैते इत्युक्तम्। अर्थात् वेदान्तवाक्यनिरूपणावसरे गीतावाक्यमुदाहृत्य तत्र कालः उक्तः इति कारणेन तस्मिन् काले कृता एव गच्छन्ति इति न वक्तव्यम्, अथवा तत्रापि कालाभिमानिन्यः देवताः एव उक्ताः, तस्मात् अभिमानिदेवताः सर्वदा भवन्ति, तस्मात् दक्षिणायने मृतोपि उपासकः ब्रह्मलोकं गच्छति। तर्हि भीष्मः उत्तरायणपर्यन्तं प्रतीक्षां कृतवान् इत्यादि कथा श्रूयते, तस्य का गतिः इति चेत् तत्र तु भीष्मः स्वस्य स्वच्छन्दतावरणख्यापनार्थं पित्रास्तेन वरः प्राप्तः वर्तते, सः वरः प्राप्तः इति कारणेन स्वस्य वरप्राप्तिं ख्यादयितुं प्रतीक्षां कृतवान् इति समाधानं दत्तं। मुख्यतया इदमेव समाधानं वेदान्तवाक्येषु अर्थात् उपनिषद्वाक्येषु अर्चिरादिमार्गः देवयानस्य नामान्तरम् अर्चिरादिमार्गः वर्णितः वर्तते, अतः ताः अभिमानिन्यः देवताः भवन्ति। गीतायां तत्र उक्तानां विषयाणां योजनम् अवश्यं कर्तव्यम् इति नियमो नास्ति इत्यपि समाधानं दत्तम्। किन्तु विष्णुपुराणे तु तथा तावान् विचारः न कृतः। एकं तु अन्ते अवश्यं वक्तव्यं सूर्यस्य विषये, विष्णुपुराणे अपि यत् वर्तते यत् भचक्रमपूर्वं शिशुमारचक्रमिति वर्णितं, ज्योतिषशास्त्रानुसारम् अस्य आधारः कोऽपि नास्ति, नान्याधारः इति वर्णनं क्रियते। किन्तु विष्णुपुराणे तु इदमपि विष्णोः स्थानं, तत्र अनेके श्लोकाः सन्ति, अङ्गमेषा त्रयी विष्णुः ऋग्यजुस्सामसंहिता विष्णुशक्तिरवस्थानं सदा नित्या सदा नित्ये करोति सा। भचक्रः भचक्रमपि विष्णोः शक्तिवशादेव तिष्ठति, सूर्योऽपि तथैव
सूर्य भगवत शक्ते अत्यंतम अभिव्यक्तम स्थान अतएव प्रसिद्धे गायत्री मंत्रे यथा वयं वदामः सूर्य ब्रह्मचैतन्यस्य उत्कृष्टम स्थान तत्र तैत्तरीयोपनिषदि सर्वत्रापि एकं ब्रह्मचैतन्यं व्याप्तम् इति वक्तुं सयश्चाय पुरुषे यश्चासावा नित्ये स एकः इति निकृष्ट उत्कृष्ट उपाधि द्वयं स्वीकर्तुं उत्कृष्टोपाधितया सूर्य उपाधितः एवञ्च सूर्ये तथा ब्रह्मचैतन्यस्य अभिव्यक्तिर्वर्तते तत्स्वरूपं वर्णयितुमेव विष्णुपुराणे विष्णुशक्तिः निरन्तरं सूर्ये वर्तते इति वर्णनं कृतम् उपनिषत्सु अन्यत्रापि यदेशोऽन्तरानित्ये हिरण्मयः पुरुषो दृश्यते इति सूर्ये कश्चन हिरण्मयः पुरुषः दृश्यते स हिरण्मयः पुरुषः अन्यः कोऽपि न भवति किन्तु यत् ब्रह्मचैतन्यं वर्तते तदेव तत्र हिरण्मयः पुरुषः इति शब्देन वर्णितम् इति ब्रह्मसूत्रे निर्णीतम् एवं सूर्यस्य भौतिकरूपापेक्षया विष्णुपुराणस्य आध्यात्मकरूपे रूपवर्णने तात्पर्यं तत्रैव पर्यवसानम् इतिहासपुराणाभ्यां वेदं समुपबृंहयेत् ಎಂಬ ಈ ವಚನ ಪ್ರಸಿದ್ಧವಾದದ್ದು. ಪುರಾಣಗಳಲ್ಲಿ ನಾವು ನೋಡೋದಾದರೆ ವಿಷ್ಣು ಪುರಾಣ ಅತ್ಯಂತ ಪ್ರಾಚೀನವಾದಂತಹ ಪುರಾಣ ಎಂಬುದು ಆಧುನಿಕ ವಿಮರ್ಶಕರ ಅಭಿಪ್ರಾಯ. ಶ್ರೀ ಶಂಕರ ಭಗವತ್ಪಾದರು ತಮ್ಮ ಭಾಷ್ಯದಲ್ಲಿ ಪ್ರಾಯ ಪುರಾಣಗಳ ಶ್ಲೋಕಗಳನ್ನು ಬಹಳ ಕಡಿಮೆ ಉದ್ಧರಿಸಿದ್ದಾರೆ. ಆದರೂ ಸಹ ಅವರು ಕೆಲವು ಕಡೆ ವಿಷ್ಣು ಪುರಾಣದ ಶ್ಲೋಕಗಳನ್ನು ಉಲ್ಲೇಖಿಸಿದ್ದಾರೆ. ಇದರಿಂದಾಗಿ ಈ ವಿಷ್ಣು ಪುರಾಣದ ಒಂದು ಮಹತ್ವವನ್ನು ನಾವು ತಿಳಿಯಬಹುದು. ನಾನು ಇಲ್ಲಿ ತೆಗೆದುಕೊಂಡಂತಹ ವಿಷಯ ವಿಷ್ಣು ಪುರಾಣದಲ್ಲಿ ಸೂರ್ಯನ ಸ್ವರೂಪ ವರ್ಣನೆ. ವಿಷ್ಣು ಪುರಾಣದಲ್ಲಿ ಈ ಬ್ರಹ್ಮಾಂಡದ 14 ಲೋಕಗಳ ಮತ್ತೆ ಖಗೋಳಶಾಸ್ತ್ರದ ಅನೇಕ ವಿಷಯಗಳ ಬಗ್ಗೆ ತುಂಬಾ ವಿವರಣೆ ಇದೆ. ಸೂರ್ಯನ ಸ್ವರೂಪವನ್ನು ಹೇಗೆ ಹೇಳಿದ್ದಾರೆ ಅಂತ ಸ್ವಲ್ಪ ಮಟ್ಟಿಗೆ ಹೇಳಿ ಬಯಸ್ತೇನೆ. ವಿಷ್ಣು ಪುರಾಣೆ ಸೂರ್ಯಾದಯ ಗ್ರಹಃ ಯತ್ರ ಸಮಷ್ಟಿತಃ ತಸ್ಯ ಜ್ಯೋತಿಶ್ಚಕ್ರಸ್ಯ ವರ್ಣನಂ ಏವಂ ಕ್ರಿಯತೆ ತಾರಾಮಯಂ ಭಗವತಃ ಶುಂಶುಮಾರಾಕೃತಿ ಪ್ರಭೋಃ ದಿವಿ ರೂಪಂ ಹರೇರ್ ಯತ್ತು ತಸ್ಯ ಕುಚ್ಛೇ ಸ್ಥಿತೋ ಧ್ರುವಃ ಸೈಷ ಭ್ರಮನ್ ಭ್ರಾಮಯತಿ ಚಂದ್ರಾದಿತ್ಯಾದಿಕಾನ್ ಗ್ರಹಾನ್ ಭ್ರಮಂತಮನುತಂ ಯಾಂತಿ ನಕ್ಷತ್ರಾನಿ ಚ ಚಕ್ರವತಿ. ಅಸ್ಯ ಅರ್ಥಃ ಜ್ಯೋತಿಶ್ಚಕ್ರಂ ಯತ್ ವಿದ್ಯತೆ ತತ್ ಭಗವತಃ ವಿಷ್ಣೋಃ ಏವ ಏಕಂ ರೂಪಂ ತಸ್ಮಿನ್ ಚಕ್ರೆ ಶುಂಶುಮಾರಾಖ್ಯೆ ಚಕ್ರೆ ಸರ್ವೇ ಗ್ರಹಾಃ ಸರ್ವಾಣಿ ನಕ್ಷತ್ರಾಣಿ ಸರ್ವಾಣಿ ಸಂತಿ ತತ್ರ ಆವಹ ಪ್ರವಹ ಇತ್ಯೇವಂ ಯೇ ಸಪ್ತ ಗ್ರಹಾಃ ವಾಯವಃ ತೈಃ ವಾಯುಪಾಶೈಃ ಇಮೇ ನಕ್ಷತ್ರ ಗ್ರಹಾಃ ಬದ್ಧಾ ಸಂತಿ ಜ್ಯೋತಿಶ್ಚಕ್ರಮಪಿ ನಿರಂತರಂ ಭ್ರಮತಿ ಇತಿ ಅಸ್ಯ ಅರ್ಥಃ. ಅಸ್ಯ ಶಿವಶುಮಾರ ಚಕ್ರಸ್ಯ ಶಿವಶುಮಾರ ಇತ್ಯುಚ್ಯತೆ ಕ್ವಚಿತ್ ಶಿಶುಮಾರ ಕ್ವಚಿತ್ ಶಿಶುಕುಮಾರ ಇತ್ಯೇವಂ ನಾಮಾನಿ ಸಂತಿ ಮೂಲಂ ಅಸ್ಮಾಭಿಃ ತೈತ್ತರೀಯ ಆರಣ್ಯಕ್ಕೆ ದ್ರಷ್ಟುಂ ಶಕ್ಯಂ ತತ್ರ ಭೂ ಪ್ರಪದ್ಯೆ ಭುವ ಪ್ರಪದ್ಯೆ ಇತ್ಯೇವಂ ಉಪಸ್ಥಾನಂ ಉಪಕ್ರಮ್ಯ ಬ್ರಹ್ಮಣ ಉಪಸ್ಥಾನಂ ತತ್ರ ವರ್ಣಿತಂ ಏವಂ ಉಪಕ್ರಮ್ಯ ಅಂತೆ ಶಿವಶುಮಾರಾಖ್ಯೆ ಚಕ್ರೆ ವಿವಿಧಾ ದೇವತಾಃ ಸಂತಿ ಉಕ್ತ್ವಾ ಸ ಏಷ ದಿವ್ಯ ಶಾಕ್ವರ ಶಿಶುಮಾರ ಇತಿ ವರ್ಣಿತಂ. ಅನಂತರಂ ತತ್ರ ಯಥಾ ದೇವತಾ ವರ್ಣನ ದೃಶ್ಯತೆ ತಥೈವ ವಿಷ್ಣುಪುರಾಣೆ ಇತಿ ಶಿವಶುಮಾರಸ್ಯ ವಿವಿಧೇಷು ಅವಯವೇಷು ದೇವತಾನಾಂ ಅವಸ್ಥಿತಿ ವರ್ಣಿತಂ. ಶಿವಶುಮಾರಸ್ಯ ಪುಚ್ಛ ಭಾಗೇ ಧ್ರುವಃ ಸ್ಥಿತಃ ವಿಷ್ಣುಪುರಾಣಾನುಸಾರಂ ಯಃ ಯಾಂ ಕಥಾ ವಯಂ ಜಾನೀಮಃ ಉತ್ತಾನಪಾದಸ್ಯ ಪುತ್ರಃ ಸ ಏವ ವರಂ ಪ್ರಾಪ್ಯ ತಸ್ಯ ಜ್ಯೋತಿಷ್ಠಕ್ರಸ್ಯ ಪುಚ್ಛಭಾಗೆ ಸ್ಥಿತಃ ಇತಿ ವರ್ಣನ ದೃಶ್ಯತೆ. ಯದ್ಯದಿದಂ ಆರಣ್ಯಕೆ ಅಥವಾ ಭಾಷ್ಯ ನಾಸ್ತಿ ವಿಷ್ಣುಪುರಾಣೆ ಅಯಂ ಅಂಶಃ ನಿಬದ್ಧೋ ವರ್ತತೆ ಇತಿ ಏಕೋ ವಿಶೇಷ. ಅನಂತರ ಸೂರ್ಯಸ್ಯ ಗತಿ ಸೂರ್ಯಸ್ಯ ಗತಿ ವಿಷಯ ಅಧ್ಯಾಯ ದ್ವಯಂ ತತ್ರ ಅಸ್ತಿ ತತ್ರ ಸಾರ ಮಾತ್ರ ಮಯ ಉಚ್ಯತೆ. ಸೂರ್ಯಸ್ಯ ಗತಿ ಉತ್ತರಾಯಣ ದಕ್ಷಿಣಾಯನ ಕಾಲಯ ವಿಪರೀತ ಭವತಿ ತದ್ಯತ ಕುಲಾಲಚಕ್ರಸ್ಯ ಅಂತೆ ಸ್ಥಿತಃ ಶೀಘ್ರಂ ಚಲತಿ ತಥೈವ ಸೂರ್ಯಃ ದಕ್ಷಿಣಾಯನೆ ಶೀಘ್ರಂ ಚಲತಿ ಕುಲಾಲಚಕ್ರ ಮಧ್ಯೆ ಸ್ಥಿತಃ ಮಂದಂ ಚಲತಿ ತಥೈವ ಉತ್ತರಾಯಣೆ ಸೂರ್ಯಃ ಮಂದಂ ಚಲತಿ ಯಥಾ ಏಕಸ್ಮಿನ್ ಅಹೋರಾತ್ರಾತ್ಮಕೆ ದಿವಸೆ ತ್ರಿವಿಶನ್ ಮುಹೂರ್ತಃ ಭವಂತಿ ಏತೇಷು ಸಪ್ತವಿಂಶತಿ ನಕ್ಷತ್ರಾಣಾಂ ಚಕ್ರಂ ಸೂರ್ಯಃ ಪರಿಭ್ರಮತಿ
दक्षिणायने द्वादशभिः मुहूर्तैः सार्धत्रयोदश नक्षत्राणि सञ्चरति स एव दिवाकालः इतर सार्धत्रयोदश नक्षत्राणि अष्टादश मुहूर्तैः सञ्चरति स एव रात्रिकालः एतदेव उत्तरायणे विपरीतं भवति अत एव दक्षिणायने रात्रिकालः अधिकः दिवाकालः न्यूनः उत्तरायणे च दिवाकालः अधिकः रात्रिकालश्च न्यूनः इति इदं वयम् अनुभवामः अनन्तरं मेषादौ तुलादौ च दिवारात्रिकालः समानः वर्षे द्विवारमिदं भवति मेषादौ तुलादौ च तदेव दिनं विषुवद्दिनम् इति कथ्यते अत्यन्तम् इदं धार्मिक अनुष्ठानार्थं प्रशस्तं दिनमिति विष्णुपुराणे वर्णितम् अयं विषयः ज्योतिषशास्त्रधर्मशास्त्रेणापि सम्बद्धो वर्तते अनन्तरं सप्ताश्वरथमारूढः सूर्यः इति वयं पठामः तेषां विषये वेदे निरूपणं दृश्यते तत्र ऋग्वेदे अनेके मन्त्रास्सन्ति हिरण्मयेन सवितारथेन देवो याति भुवनानि पश्यन् इति ऋग्वेदे श्रूयते अत्र सूर्यस्य सप्ताश्वाः श्रुताः उदुत्यं जातवेदसं देवं वहन्ति केतवः दृशे विश्वाय सूर्य केतुशब्दः अश्ववाचकः इति सायणभाष्ये लिखितम् एवमेव अपराश्रुतिः सप्तत्वा हरितो रथे वहन्ति देवसूर्य अनन्तरं विरुक्तौ व्याख्याने उतादः पुरुषे गविसूरश्चक्रं हिरण्ययं न्यैरयद् रथीतमः इति रुङ्मन्त्रम् उदाहृत्य सूर्यः रथी भवति किन्तु लोके बहवः रथिनः अयं तु सूर्यः क्षणमपि अनवस्थाय निरन्तरं चलति अतः अयं रथीतमः इति वर्णितः इति निरुक्तव्याख्यायां दर्शितम् अनन्तरं तस्य असाधारणं गमनमेव अन्यस्मिन् मन्त्रे तरणिर्विश्वदर्शको ज्योतिष्कृतसि सूर्य विश्वमाभासिरोचनम् इत्यस्मिन् मन्त्रे वर्णितमस्ति तस्य अर्थः भवति हे सूर्य त्वं तरणिः असि अर्थात् अन्येन गन्तुम् अशक्यस्य महतः अध्वनः गन्ता असि इति सायणभाष्ये तत्र सूर्यस्य गतिविषये श्लोकः उदाहृतः यः श्लोकः श्रीमद्भिः प्रातःकाले उदाहृतः योजनानां सहस्रे द्वे द्वे शते द्वे द्वे च योजने एतेन द्विषार्थेन क्रममाण नमोऽस्ति अत्र निमेष इति पदं यद्वर्तते इदानीं यद्वयं मिनिट् इत्यस्मिन् अर्थे कन्नडभाषायां निमिष ಎಂತ ಯಾವ ಅರ್ಥದಲ್ಲಿ ಹೇಳ್ತೇವೆ ಆ ಅರ್ಥದಲ್ಲಿ ಇಲ್ಲ ಯಾಕೆಂತಂದ್ರೆ ನಮ್ಮ ಪ್ರಾಚೀನರು ಗಣನೆ ಮಾಡುವಂತೆ ನಿಮೇಷ ಅನ್ನೋದು ಅತ್ಯಂತ ಸೂಕ್ಷ್ಮವಾದ ಕಾಲ ಕಂಠ ರೆಕ್ಕೆಯನ್ನು ಮಿಟಿಸುವಂತಹ ಕಾಲ ಆ ರೀತಿಯಲ್ಲಿ ಅಷ್ಟು ಸಣ್ಣ ಒಂದು ಅವಧಿಯಲ್ಲಿ ಇದನ್ನ ಆಧುನಿಕ ಪರಿಭಾಷೆ ಹೇಳಬೇಕಂದ್ರೆ ಒಂದು ಯೋಜನೆ ಅಂತಂದ್ರೆ 15 ಕಿಲೋಮೀಟರ್ ಅದನ್ನ 28,626 ಕಿಲೋಮೀಟರ್ಗಳಷ್ಟು ಅವನು 30 ನಿಮೇಶಗಳಲ್ಲಿ ಕ್ಷಣಿಸಿ ಅರ್ಧ ನಿಮಿಷ ಕಾಲದಲ್ಲಿ ಅವನು ಕ್ರಮಿಸ್ತಾನೆ ಅಂತ ಅಲ್ಲಿ ವರ್ಣನೆ ಇದೆ ಆಮೇಲೆ ಆರೋಗ್ಯ ಭಾಸ್ಕರಾದಿಚ್ಛೆ ಅಂತ ಪ್ರಸಿದ್ಧವಾದ ಉಕ್ತಿ ಇದೆ ಅದು ವೇದದಲ್ಲಿ ಸಹ ತರಣಿ ಶಬ್ದಕ್ಕೆ ಇನ್ನೊಂದು ವ್ಯಾಖ್ಯಾನ ಮಾಡ್ತಾ ಭಾಷ್ಯಕಾರ ಹೇಳ್ತಾರೆ ತರಣಿ ಶಬ್ದಕ್ಕೆ ರೋಗಾನಾಂ ತಾರಕ ಇತಿ ಅರ್ಥ ವಿಶ್ವಮಾಭಾಸಿ ರೋಚನ ವಿಶ್ವ ಪ್ರಕಾಶ ಇತಿ ಅನಂತರ ಇನ್ನೊಂದು ಅರ್ಥವನ್ನು ಹೇಳಿದ್ದಾರೆ ವಿಶ್ವಮಾಭಾಸಿ ರೋಚನಂ ಇತ್ಯಸ್ಯ ಅನ್ಯ ಅರ್ಥ ಚಂದ್ರಾದೀನಾಂ ರಾತ್ರೌ ಪ್ರಕಾಶಯಿತ ಅನ್ಯತ್ರ ವಿಷ್ಣು ಪುರಾಣೆ ಇದನ್ನು ಲಭ್ಯತೆ ವಿಷ್ಣು ಪುರಾಣೆ ಸೂರ್ಯರಶ್ಮಿ ಸುಷುಮ್ನಾಯಃ ತರ್ಪಿತಸ್ತೇನ ಚಂದ್ರಮಾಃ ಕೃಷ್ಣಪಕ್ಷೇ ಅಮರೈಃ ಶಶ್ವತ್ ಪೀಯತೆ ವೈ ಸುಧಾಮಯ ಅಯಮರ್ಥ ಸೂರ್ಯ ಸ್ವೀಯ ಸುಷುಮ್ನಾಖ್ಯ ರಶ್ಮಿವಿಶೇಷೇಣ ಚಂದ್ರಂ ಪೋಷಯತಿ ತಸ್ಯ ಚಂದ್ರಸ್ಯ ಕಲಾಂ ಶುಕ್ಲಪಕ್ಷೇ ದೇವಾಃ ಕೃಷ್ಣಪಕ್ಷೇ ಪಿತರಶ್ಚ ಪಿಬಂತಿ ಅಯಮರ್ಥ ವೇದೇತಿ ದೃಶ್ಯತೆ ಏತದರ್ಥ ನಿರುಕ್ತೆ ಸುಷುಮ್ನ ಸೂರ್ಯರಶ್ಮಿಶ್ಚಂದ್ರಮಾಹ ಇತಿ ಮಂತ್ರ ಉದಾಹೃತಃ ಯದ್ಯಪಿ ಅಸ್ಯ ಮಂತ್ರಸ್ಯ ಸಾಯಣ ಭಾಷ್ಯೆ ಗಂಧರ್ವಾಣಾಂ ಇಮಾನಿ ನಾಮಾನಿ ಸುಷುಮ್ನಃ ಸೂರ್ಯರಶ್ಮಿ ಇತ್ಯುಕ್ತೌ ಸೂರ್ಯಸ್ಯ ರಶ್ಮಿರಿವ ರಶ್ಮಿ ಯಸ್ಯ ಸಹ ಅಂತ ಆರ್ಯ ಅರ್ಥದಲ್ಲಿ ಬರೆದಿದ್ದಾರೆ ಕಿಂತು ನಿರುಕ್ತ ವ್ಯಾಖ್ಯಾಯ ಅಂತೂ ಇದಂ ಏವಮೇವ ಯೋಜಿತಂ ಅರ್ಥಾತ್ ಸೂರ್ಯರಶ್ಮಿಭಿಃ ಚಂದ್ರಮಾ ಪ್ರಕಾಶತೆ तत्र एवं व्याख्यानमस्ति अम्मयं हि चंद्रमसो मण्डलं तत् तेजो संबंधात् दीप्तिमत् भवति ततः सर्वाः दिशः प्रकाशयन्ति जैमिनी ब्राह्मणेपि इममर्थम् उक्त्वा तौ हैतौ पिता पुत्रौ एव चंद्रमाश्चादित्याश्च इति सूर्यचंद्रयोः संबंधः वर्णितः ततः सूर्यः दृष्ट्या
सर्वस्यापि धारकः अग्नौ प्रास्ताहति सम्यक् आदित्यम् उपतिष्ठते इति प्रसिद्धं वचनमस्ति। एवमेव विष्णुपुराणे वृष्ट्या कृतमिदं सर्वं वृष्टिर्निष्पाद्यते यजा सापि निष्पाद्यते वृष्टिः सवित्रा मुनिसत्तमा वेदे प्रसमित्रमर्तो अस्तु प्रेयस्वान् इति मन्त्रे प्रेयस्वान् इत्यस्य अन्नवान् इत्यर्थः। एवं मित्रस्य चर्षणी कृतो देवस्य सा नसिम् इति मन्त्रे चर्षणी कृतः इत्यस्य वृष्टिप्रदानेन धारकस्य इत्यर्थो वर्णितः। महानारायण उपनिषदि याभिरादित्यस्तवति ताभिः पर्जन्यो वर्षति इति उल्लेखः दृश्यते। अनन्तरं सूर्यस्य पापनाशकत्वम् एवमेव रोगनाशकत्वञ्च वेदे प्रसिद्धं यथा हृद्रोगं मम सूर्य हरिवाणञ्च नाशय इति वर्तते। एवं पापनाशकत्वमपि उद्वयं तमसः परिपश्यन्तो ज्योतिरुत्तरम् इत्यस्मिन् मन्त्रे तमः शब्दः पापपरतया व्याख्यातः। तत्र यजुर्वेदस्य मन्त्रः व्याख्यायाम् उक्तः पाप्मा वै तमः पाप्मानमेव अस्मादपहन्ति। किन्तु अयं विषयः विष्णुपुराणे विशेषतया नोल्लिखितः। यथा मया दृष्टं विष्णुपुराणे आध्यात्मिकं स्वरूपं वर्णितम्, अनन्तरम् आदि भौतिकस्य स्वरूपं वर्णितम्, आदिदैवतं स्वरूपं किञ्चिदेव वर्णितम्। अनन्तरम् उदयास्तमने उदयः अस्तमनं नाम एतत् किं भवति इति विष्णुपुराणे दर्शितं। यैर्यत्र दृश्यते भास्वान् स तेषाम् उदयस्मृतः, यत्र सूर्यः दृश्यते सः तस्य उदयः, तिरोभावञ्च यत्र इति तत्रैवास्तमनं भवेत्। नैवास्तमनवर्गस्य मोदयः सर्वदा स्मृतः, उदयास्तमनाख्यपि दर्शनादर्शनं भवेत्। एवञ्च सूर्यः उदितः इत्यस्य कोऽर्थः सूर्यः अस्माकं दृष्टिमध्ये आगतः। अयम् अर्थः अन्यत्रापि नाम चान्द्रोक्यभाष्ये भगवत्पादैः उक्तम्, उदयश्च नाम सवितुः तन्निवासिनां प्राणिनां चक्षुर्गोचरतापत्तिः, तदत्रयश्च अस्तमनं न परमार्थतः उदयास्तमने स्तः इति अर्थः। अयमेव अर्थः शङ्करभाष्ये द्रष्टुं शक्यः। अनन्तरं ब्रह्मलोके किं भवति इति विष्णुपुराणे उक्तं, सूर्यस्य किरणाः ब्रह्मलोकं भासयितुम् अशक्ताः, ततः ते तत्र गत्वा प्रत्यावर्तन्ते इति। अयमेव अर्थः छान्दोग्ये ब्रह्मलोकं गतः कथं ब्रह्मलोकं गतस्य अनुभवः एवं वर्णितः, अथ तत ऊर्ध्वं नैवोदेता नास्तमेता एकर एव मध्ये स्थाता न वै तत्र ननिपुलोचः नोदीयाय कदाचन इति। अस्मिन्नपि अंशे उपनिषत् एवं विष्णुपुराणम् अनयोः साम्यं द्रष्टुं शक्यम्। रात्रौ सूर्यप्रकाशः अग्निप्रविशति इत्यर्थः वेदे प्रसिद्धः वर्तते। तत्र शतपथब्राह्मणे अग्निपावादित्यः सूर्यं प्रविशति। एवमेव ऋग्वेदे विश्वस्मा अग्निं भुवनाय देवा वैश्वानरं केतुमन्धावकण्वन्, अर्थात् देवाः दिवाकारस्य चिह्नार्थम् अग्निं सूर्यरूपेण स्थापितवन्तः। अतैव अग्निहोत्रे प्रातः सूर्याय सायम् अग्नेः च अभिर्दीयते इति प्रसिद्धम्। एवम् अयम् अर्थः सूर्य अग्न्योः सम्बन्धः, अर्थात् सूर्य एव अग्निः अग्निरेव सूर्यः। ऋग्वेदेऽपि मूर्धादिवो भवति सूर्य मूर्धादिवो भवति नक्तमग्निः, ततः सूर्यो जायते प्रातरुदयन् इति। य एव दिवाकाले सूर्यः आसीत् सः रात्रौ अग्निर्भवति इति वर्णितम्। अनन्तरं सन्ध्याकाले अर्घ्यप्रदानविषये तैत्तरीयारण्यके या कथा वर्णिता वर्तते सा विष्णुपुराणे तथैव उपलभ्यते। तत्र रक्षानुं सिहवापुरोन् वाक्ये तपोग्रमतिष्ठन्त इति आरण्यके यद्वर्णितमस्ति तत्र एवं कथा अस्ति, मन्देहाः इति राक्षसाः तेषां ब्रह्मणः वरप्रसादात् अक्षयं शरीरं प्रतिदिनं तत् शरीरं नश्यति किन्तु पुनः शरीरं भवति, ते सूर्यं खादितुम् आगच्छन्ति। अतः तस्मिन् काले ब्राह्मणैः सन्ध्याकाले अर्घ्यप्रदानं कर्तव्यम्।